श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीवेदपुरुषाय नमः। श्रीगुरुभ्यो नमः। गणनाथसरस्वती रविशुक्रबृहस्पतीन् पञ्चैतान् संस्मरन् नित्यं वेदवाणीं प्रवर्तयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ भूर्भुवः स्वाहा विदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। हरिः ॐ। ईघेत्वोर्जेत्वाब्बायवस्थदेवो वाह सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमग्न्या इन्द्राय भागं प्रजावतीरनमीवा अयक्ष्मामावस्तेन ईशतमागशघुंसो ध्रुवा अस्मिन् गोपतौ स्यात् बह्वीर्जजमानस्य पशून् पाहि वसोः पवित्रमसिद्यौरसि पृथिव्यसि मातर्ष्वनु कर्मोऽसि विश्वधा असि परमेण धाम्ना दृग्घुं हस्वमाह्वार्मा ते जज्ञपदर्भारेखीत वसोः पवित्रमसि शतधारं वसोः पवित्रमसि सहस्रधारं देवस्त्वा सविता पुनाद्वसोः पवित्रेण शतधारेण सुपुवा कामदुक्षाः सा विश्वायुः सा विश्वकर्मा सा विश्वधायाः इन्द्रस्य त्वा भागघुं सोमेनातनचमि विष्णु हव्यघुं रक्ष अग्नेऽव्रतपते व्रतञ्चरिख्यामि तच्छकेयन्तन्मे राध्यताम् इदमहमनृतात् सत्यमुपैमि कस्त्वा जुनक्ति सत्त्वा जुनक्ति कस्मै त्वा जुनक्ति तस्मै त्वा जुनक्ति कर्मणे वां वेखाय वां प्रत्युष्टघुं रक्षाः प्रत्युष्टा अरातयो निष्टप्तघुं रक्षो निष्टप्ता अरातयाः उर्वन्तरिक्षमन्वेमि धूरसि धूर्वधूर्वन्तं धूर्वतं ज्योस्मान् धूर्वति तं धूर्वजं वयन् धूर्वामः देवानामसि बह्नितमघुं सस्नितमं वप्रीतमं जुष्टतमं देवहूतमं अहरुतमसि हवृद्धानन्दृघुं हस्वमाह्वार्मा ते चज्ञपदर्भारेखीत विष्णुस्त्वाक्रमतामुर्वातायापहदघुं रक्षो जच्छन्तां पञ्च देवस्य त्वा सवितुः अप्रसवेष्विनुर्बाहुभ्यां पूष्णोस्ताभ्याम् अग्नये जुष्टं गृह्णाम्यग्निहोमाभ्यां जुष्टं गृह्णामि भूताय त्वा नारातयेश्वरभिविख्येखन्दृग्घुं हन्तां दुर्जाः पृथिव्यामुर्वन्तरिक्षमन्वेमि पृथिव्यास्त्वा नाभौ सादयाम्यदित्या उपस्थेऽग्ने हव्यघुं रक्ष पवित्रे स्थो वैष्णव्यौ सवितुर्वाः प्रसव उत्पुणाम्यच्छदरेण पवित्रेण सूर्यस्य रश्मिभिः। देवीरापो अग्रे गुवो अग्रे पुवोऽग्र इममद्य जज्ञन्नयताग्रे जज्ञपतिघुं सुधा त्वं जज्ञपतिं देवयुवम्। जुखमा इन्द्रो वृणीतव्रतरतूर्जे जूयमिन्द्रमवृणीध्वं वृत्रतूर्जे प्रोक्षितास्थ। अग्नये त्वाजुष्टं रोक्षाम्यग्निघोमाभ्यां त्वाजुष्टं रोक्षामि। दैव्याय कर्मणे शुन्धध्वं देवयज्ञायै यद्वो शुद्धाः पराजग्नुरिदं वस्तच्छुन्धामि। शर्मास्य वधूतघ्गुं रक्षो वधूता अरातयोदित्यास्त्वगसि प्रतित्वा दितिर्वेत्तु। अद्रिरसिवानस्पत्यो ग्रावासि पृथुबुध्नाः प्रतित्वादित्यास्त्वगवेत्तु। अग्नेस्तनूरसिवाचोऽभिसर्जनं देववीतये त्वा गृह्णामि बृहद्ग्रा वासिवानस्पत्याः स इदं देवेभ्यो हविः शमीख्वसु शमि शमीख्व। हविःक्रेदेहि हविःक्रेदेहि। कुक्कुटोऽसि मधुजिह्व इघमूर्जमावदत्वया वयघुं सङ्घा तघुं सङ्घातञ्जेक्मब्बरेखवृद्धमसि प्रतित्वा बरेखवृद्धं वेत्तु परापूतघुं रक्षाः परापूता अरा तयोपहतघुं रक्षोऽब्बायुर्वोऽभिभिनक्तु देवो वाः सविता हिरण्यपाणिः प्रतिगृह्णात्वच्छिदरे णपाणिनां। दृष्टिरस्य पाग्ने अग्निमामादञ्जहि निःक्रव्यादघुं सेधा देवयजम्बः। ध्रुवमसि पृथिवीन्द्रघुं ब्रह्मवनित्वा क्षत्रवनिसजातवन्युपदधामि भ्रातृव्यस्य वधाय। अग्ने ब्रह्मगर्भिणीक्वधरुणमस्यन्तरिक्षन्द्रघुं ब्रह्मवनित्वा क्षत्रवनिसजातवन्युपदधामि भ्रातृव्यस्य वधाय। धर्त्रमसि दिवन्द्रिघुं ब्रह्मवनित्वा क्षत्रवनिसजातवन्युपदधामि भ्रातृव्यस्य वधाय। विश्वाभ्यस्त्वाशाभ्य उपदधामि चेतस्थोऽर्ध्वचितो भृगूणा मङ्गिरसान्तपसातप्यध्वम्। शर्मास्य वधूतघुं रक्षो वधूता अरातयो दित्यास्त्वगसि प्रतित्वादितिर्वेत्तु। धिघाणासि प्रभवति अप्रतित्वादित्यास्त्वगवेत्तु दिवस्कम्भनीरसि धिघणासि पार्वतेय प्रतित्वा प्रभवति वेत्तु धान्यमसि धेनुहि देवान्। प्राणायत्वोदानायत्वाभ्यानायत्वा दीर्घामनुप्रसितिमायुखेधां देवो वाः सविता हिरण्यपाणिः प्रतिगृह्णात्वच्छिदरेण पाणिना चक्षुघे त्वा महीनां पयोसि। देवस्य त्वा सवितुः अप्रसवेष्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां सम्भपामि समाप ओखधीभिः समोखधयोरसेन सघ्गुरेवतीर्जगतीभिः पृच्छन्दाघुसं मधुमतीर्मधुमतीभिः पृच्छन्तां। जनयत्यै त्वा सञ्जौमीदमग्नेरिदमग्निकोमयोरिके त्वा घर्मोऽसि विश्वायुरुप्रधा उरुप्रधसवो। ऋते यज्ञपतिः प्रथतामग्निष्टे त्वचं माहिगुंसि यद्देवस्त्वा सविता श्रपयतु बर्हिष्ठे धीनाके माभिर्मासं विक्था अतमेरुर्जज्ञोतमेरुर्जमानस्य प्रजा भूयात्रिता यत्वा द्विता यत्वैकता यत्वा देवस्य त्वा सवितुः अप्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् आददेध्वरकृतं देवेभ्य इन्द्रस्य बाहुरसि दक्षिणाः सहस्रवृष्टिः शततेजावायुरसि तिग्मतेजाद्विखतुवबधाः पृथिवी देवयजन्यो खद्यास्ते मूलं माहिगुंसिखं व्रजं गच्छ गोष्ठानं बर्खतु ते द्यौर्बधा न देवसविताः परमस्यां पृथिव्याघुंशते न पाशैर्ज्योष्मान् द्वेष्टिजञ्च भयन्द्विखमस्तमतो मामौक अपाररुं पृथिव्यै देवयजनाद्विद्या संव्रजं गच्छ गोष्ठानं बर्खतु ते द्यौर्बधा न देवसविताः परमस्यां पृथिव्याघुंशते न पाशैर्ज्योष्मान् द्वेष्टिजञ्च भयन्द्विखमस्तमतो मामौक अररो दिवं मा पप्तोद्रप्सस्तेद्यां मा स्कन्व्रजं गच्छ गोष्ठानं बर्खतु ते द्यौर्बधान देवसविताः परमस्यां पृथिव्याघुंशते न पाशैर्ज्योष्मान् द्वेष्टिजञ्च भयन्द्विखमस्तमतो मामौक गायत्रेण त्वा छन्दसा परिगृह्णामि त्रैष्टुभेन त्वा छन्दसा परिगृह्णामि जगतेन त्वा छन्दसा परिगृह्णामि सूक्ष्मा चासि शिवा चासि स्योना चासि सुखदा चास्यूर्जस्वती चासि पयस्वती च पुरा क्रूरस्य विसरेपोऽभिरप्षिण्णुदादाय पृथिवीयञ्जीवदानुम् जामैरयंश्चन्द्रमसि स्वधाभिस्तामुधीरासो अनुदिश्य जजन्ते प्रोक्षणीरासादयद्विखतु अब्बधोऽसि प्रत्युष्टघ्गुं रक्षाः प्रत्युष्टा अरातयो निष्टप्तघ्गुं रक्षो निष्टप्ता अरातयाः अनिशितोऽसि सपत्नक्षिद्वाजिनन्त्वाब्बाजेध्यायै सम्मार्ज्मि प्रत्युष्टघ्गुं रक्षाः प्रत्युष्टा अरातयो निष्टप्तघ्गुं रक्षो निष्टप्ता अरातयाः अनिशितासि सपत्नक्षिद्वाजिनीयन्त्वाब्बाजेध्यायै सम्मार्ज्मि अदित्यैरास्नासि विष्णोर्वेखपोऽस्यूर्जे त्वा दब्धेन त्वा चक्षुषावपश्यामि अग्नेर्जिह्वासि सुहूर्देवेभ्यो धाम्ने धाम्ने मे भव जजुखे यजुखे सवितुस्त्वा प्रसव उत्पुनाम्यच्छदरेण पवित्रेण सुवर्जस्य रश्मिभिः सवितुर्भाः प्रसव उत्पुनाम्यच्छदरेण पवित्रेण सूर्यस्य रश्मिभिः तेजोषि शुक्रमस्यमृतमसि धाम नामासि प्रियं देवानामनादृष्टन् देवयजनमसि। हरिः ॐ। कृष्णोऽस्याघरेष्ठोऽग्नये त्वायुष्टं रोक्षामि बरेहि खेत्वाजुष्टां रोक्षामि बरेहिरसि सृग्भ्यस्त्वा जुष्टं रोक्षाम्यनित्ययभ्युन्दनमसि विष्णोस्तुपोऽस्यूर्णं रदसन्त्वास्त्रेणामि स्वा सस्थां देवेभ्यो भुवपतये स्वाहा भुवनपतये स्वाहा भूतानां पतये स्वाहा। गन्धर्वस्त्वा विश्वावसुः परिदधातु विश्वस्यारिष्ट्यै जजमानस्य परिधिरस्यग्निरीड ईडिताः। इन्द्रस्य बाहुरसि दक्षिणो विश्वस्यारिष्ट्यै जजमानस्य परिधिरस्यग्निरीड ईडिताः। मित्रावरुणौ त्वोत्तरताः परिधत्तां ध्रुवेण धर्मणा विश्वस्यारिष्ट्यै जजमानस्य परिधिरस्यग्निरीड ईडिताः। वीतिहोत्रं त्वा कवेद्युमन्दघुं समिधीमहि अग्ने बृहन्तमुध्वरे समिदसि सूर्जस्त्वा पुरस्तात् पातु कस्याश्चिदभिषस्त्यै सवितुर्बाहूस्थ ऊर्णं रदसन्त्वास्त्रेणामि स्वासस्थं देवेभ्य आत्वाब्बसवो रुद्रा आदित्याः सदन्तु। घृताच्यसि जुहुवर्णाम्ना सेदं प्रियेण धाम्ना प्रियघुंसद आसीद घृताच्यस्युपभिन् नाम्ना सेदं प्रियेण धाम्ना प्रियघुंसद आसीद घृताच्यसि ध्रुवा नाम्ना सेदं प्रियेण धाम्ना प्रियघुंसद आसीद प्रियेण धाम्ना प्रियघुंसद आसीद। ध्रुव असदनृतस्य जोनौ ताभिष्णु पाहि पाहि जज्ञं पाहि जज्ञपतिं पाहि मान् जज्ञन्यम्। अग्ने वाजजिद्वाजन्त्वा सरिख्यन्तं वाजजितघुंसं मार्ज्मि। नमो देवेभ्यः स्वधा पितरेभ्यः सुयमे मे भूयास्तमस्कन्नमद्य देवेभ्य आज्यघुंसं भ्रिया समङ्घ्रिणा विष्णु मात्वा वक्रमेघं वसुमतीमग्ने ते छाया मुपस्थेघं विष्णुस्थानमसीत इन्द्रो वीर्जमग्रेणु दूर्ध्वोध्वर आस्थात। अग्नेर्वेरेहोत्रं वेर्दूत्यमवतां त्वान्द्या वा पृथिवी अवत्वन्द्या वा पृथिवी स्विष्टकृद्देवेभ्य इन्द्र आज्ये न हविखा भूत् स्वाहा संज्योतिखा ज्योतिः। मयीदमिन्द्र इन्द्रियं दधात्वस्मान् रायो मघवानः सचन्ताम्। अस्माकघुं सन्त्वा शिखाः सत्यानाः सन्त्वा शिख उपहूता पृथिवी मातोपमां पृथिवी माता वयता मग्निराग्नीयद्रात् स्वाहा। उपहूतोद्यौः पीतोपमान्द्यौः पीता भयतामग्निराग्नीयद्रात् स्वाहा। देवस्य त्वा सवितुः अप्रसवेश्विनोर्बाहुभ्यां पूष्णोस्ताभ्यां प्रतिगृह्णाम्यग्नेष्ट्वास्येन प्राश्नामि। एतन्ते देव सवितर्जज्ञं प्राहुर्बृहस्पतये ब्रह्मणे। तेन जज्ञमवतेन जज्ञपतिं तेन मामव मनुजूदर्जुगदामाज्यस्य बृहस्पतिर्जज्ञमिमं तनुवत्वरिष्टं जज्ञगुंसमिमं दधातु। विश्वे देवास इह मादयन्तामु। प्रतिष्ठ एखाते अग्ने समित्तया वर्धस्व च प्यायस्व वर्धिखीमहि च भयमा च प्यासिखीमहि अग्ने वाजजिद्वाजन्त्वासस्रेवाग्गुं सम्मार्ज्मि अग्निकोमयोरुज्जितिमनुवज्जेघं वाजस्य मा प्रसवेन प्रोहामि अग्निकोमौ तमपनुदताञ्जोऽस्मान् वेष्टिजं च भयन्द्विकमो वाजस्यैनं प्रसवेनापोहामि इन्द्राग्न्योज्जितिमनुवज्जेघं वाजस्य मा प्रसवेन प्रोहामि इन्द्राग्नितमपनुदताञ्जोऽस्मान् वेष्टिजं च भयन्द्विकमो वाजस्यैनं प्रसवेनापोहामि वसुभ्यस्त्वा रुद्रेभ्यस्त्वादित्येभ्यस्त्वा सञ्जानाथान्द्याव पृथिवीमित्रावरुण उत्वा वृष्ट्यावताम् व्यन्तु वयोक्तघूरिहाणामरुतां बृहतीर्गच्छवश वृष्णिर्भूवत्वा दिवं गच्छ ततो नो वृष्टिमावह चक्षुपा अग्नेसि चक्षुर्मे पाहि जं परिधिं पर्जदत्था अग्ने देवपाणिभिर्गुह्यमानाः तन्त एतमनुजोखं भराम्येखने त्वदपचेतयाता अग्नेः प्रियं पातोपीतम् सगुस्रवभागास्थेखा बृहन्ताः प्रस्तरेष्ठाः परिधेयाश्च देवाः इमां वाचमभिविश्वे गृह्णन्त आसद्यास्मिन् बर्हि खिमादयध्वगुस्वाहा बाटो घृताचीस्थो धुर्जौ पादघ्गुं सुम्ने स्थाः सुम्ने मा धत्तं जज्ञानमश्च त उप च जज्ञस्य शिवे सन् तिष्ठस्व स्विष्टे मे सन् तिष्ठस्व अग्ने दब्धायो शीतमपाहि मादिद्योः पाहि प्रसित्यै पाहि दुरिष्ट्यै पाहि दुरद्मन्या अविखन्नाः पितुं कृणु सुखदा जो नौ स्वाहा बाडग्नये संवेशपतये स्वाहा सरस्वत्यै जशो भगिन्यै स्वाहा वेदोऽसि जेन त्वं देव वेद देवेभ्यो वेदो भवस्तेन मह्यं वेदो भूयाः देवा गातुविदो गातुं वित्वा गातुमित मनसस्पद इमं देव जज्ञगुस्वाहा वातेधाः सम्बर्हिरङ्तागुहविखाघृतेन समादित्यैर्वसुभिः सम्मरुद्भिः समिन्द्रो विश्वदेवेभिरङ्तान् दिव्यन्न भो गच्छतु जत्स्वाहा कस्त्वाभिमुञ्चति सत्त्वाभिमुञ्चति कस्मै त्वाभिमुञ्चति तस्मै त्वाभिमुञ्चति पोखाय रक्षसां भागोऽसि संवर्चसा पयसा सन्तनूभिरगन्महि मनसा सग्गुं शिवेन त्वष्टासु दत्रोऽभिदधातुरायो नुमार्ष्टु तन्वो चद्विलिष्टम् दिवि विष्णुर्व्यकरगुस्तजागतेन छन्दसा ततो निर्भक्तो जोऽस्मान् द्वेष्टिजं च वयं विकमोऽन्तरिक्षे विष्णुर्व्यकरगुस्तत्रैष्टुभे। नच्छन्दसा ततो निर्भक्तो जोऽस्मान् द्वेष्टिजं च भयन् द्विकमाः पृथिव्यां विष्णुर्व्यकरगुस्तगायत्रेण छन्दसा ततो निर्भक्तो जोऽस्मान् द्वेष्टिजं च भयन् द्विकमोऽस्मादन्नादस्यै प्रतिष्ठाया अगन् मस्वाहा संज्योतिखा भूम स्वयंभूरश्रेष्ठो रश्मिर्वर्चोदा असिवर्चो मे देहि सूर्यस्यावृतमन्वावर्ते अग्ने गृहपते सुगृहपतिस्त्वयाग्नेऽहं गृहपतिना भूयासग्हु सुगृहपतिस्त्वं मयाग्ने गृहपतिना भूयाः अस्थूरिणौ गार्हपत्यानि सन्तु शतघ्गुहिमाः सूर्यस्यावृतमन्वावर्ते अग्ने अभ्रतपते अभ्रतमचारिखन्तदशकन्तन्मेराधीदमहञ्ज एवास्मि सोऽस्मि अग्नये कव्यवाहनाय स्वाहा सोमाय पितरे मते स्वाहा अपहता असुरा रक्षागुंसिभ्येदिखदाः जे रूपाणि प्रतिमुञ्चमाना असुराः सन्ताः स्वधया चरन्ति परापुरो निपुरो जे भरञ्जग्निष्टाल्लोकात् प्रणुदात्यस्मात् अत्र पितरो मादयध्वञ्जथा भागमावृखायध्वम् अमी मदन्त पितरो जथा भागमावृखायिखत नमो वः पितरो रसाय नमो वः पितराः शोकाय नमो वः पितरो जीवाय नमो वः पितराः स्वधायै नमो वः पितरो घोराय नमो वः पितरो मन्यवे नमो वः पितराः पितरो नमो वो गृहन्नाः पितरो दत्तसतो वः पितरो देख्मै दद्वाः पितरो अभ्भास आदत्त पितरो गर्भं कुमारं भुकरस्रजम् जथेह पुरुखो सत ऊर्जं वहन्तीरमृतं घृतं पयाः कीलालं परिसृतं स्वधास्थ तर्पयत मे पितरेन्न। हरिः ॐ। समेधाग्निन्दुवस्यत घृतैर्बोधयतातिथिम् अस्मिन् हव्याजुहोतन सुसमिद्धाय शोचिखे घृतन्ति अभ्रञ्जुहोतन अग्नये जातवेदसे तन्त्वा समिद्भिरङ्गिरो घृतेन वर्धयामसि बृहच्चोचाजविष्ठ्य उपत्वाग्नेह विक्मतीर्घृताचीर्जन्तुहर्जत जुखस्व समिधो मम भूर्भुवः स्वर्द्यौरिव भूम्ना पृथिवी बरिम्णा तस्यास्ते पृथिवी देवयजनिपृष्ठेऽग्निमन्नादमन्नाद्यायादधे आयङ्गौः वृष्णिरक्रमीदसदन्नमातरं पुराः पितरं च प्रयन् स्वाहा अन्तश्चरति रोचनास्य प्राणादपानति व्यख्यन्महिखो दिवं त्रिगुंश्रद्धामभिराजति वाक्पतङ्गाय धीयते प्रतिवस्तोरहद्युभिः अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्याः स्वाहा। अग्निर्वर्चो ज्योतिर्वर्चाः स्वाहा सूर्योऽवर्चो ज्योतिर्वर्चाः स्वाहा ज्योतिः सुवर्चाः सुवर्चो ज्योतिः स्वाहा सजुर्देवेन सवित्रा सजूरात्र्येन्द्रवत्या जुखाणो अग्निर्वेतु स्वाहा सजुर्देवेन सवित्रा सजूरुखसेन्द्रवत्या जुखाणः सूर्योऽवेतु स्वाहा। उपप्रयन्तो अध्वरं मन्त्रं वोचेमाग्नये आरे अस्मे च शृण्वते। अग्निर्मूर्धा दिवाः ककुत्पतिः पृथिव्या अयम् अपाग्गुरेताग्घुंसि जिन्वति उभावामिन्द्राग्नी आहुवध्या उभाराधसाः सहमादयध्यै उभादाताराविखाग्गुरयीणामुभाब्बारस्य सातये हुवेवाम् अयन्तेजो निर्ऋत्वियो जतो जातो अरोचधाः तञ्जानन्नग्न आरोहाथानो वर्धयारयिम् अयमिह प्रथमो धायि धातृभिरेहोता जजिष्ठो अध्वरेख्वीड्याः जमप्नवानो मृगवो बिरुरुचुर्वने खुचितरं बिभ्रं विषे विषे अस्य प्रत्नामनुद्युदघ्नो शुक्रन्दुदुर्हे अर्हयाः पयाः सहस्रसामृखिं तनूपा अग्नेसि तन्वं मे पाश्जायुर्दा अग्नेस्यायुर्मे देहि वर्चोदा अग्नेसि वर्चो मे देहि अग्ने जन्मे तन्वा ऊनन्दन्म आपृण इन्धानास्त्वा शतघ्नु हिमाद्युमन्दघ्नु समिधीमहि वयस्वन्तो अव्यस्कृतघ्नु सहस्वन्ताः सहस्कृतम् अग्ने सपत्नदम्भनमदब्धासु अदाभ्यम् चितरावसु स्वस्ति ते पारमशीय सन्त्वमग्ने सूर्यस्य वर्चसा गताः समरेखीणागुस्तुतेन संप्रियेण धाम्ना समहमायुखा संवर्चसा संप्रजया सघूरा यस्पोखेणग्मिखीय अन्धस्थान्धो वो बक्षीयमहस्थमहो वो बक्षीयोर्जस्थोर्जं वो बक्षीयरायस्पोकस्थरायस्पोखं वो बक्षीय रेवतीरमध्वमस्मिन् योनावस्मिन् गोष्ठेऽस्मिन् लोकेऽस्मिन् क्षये इहैवस्तमापगात सघ्गोहितासि विश्वरूप्यूर्जामाविषगौपत्येन उपत्वाग्ने दिवे दिवे दोखावस्तर्धियाभयम् नमो भरन्द एमसि राजन्दमध्वराणां गोपामृतस्य दीदिविं वर्धमानगुस्वेदमे सनः पितेव सूनवेग्ने सुपायनो भव स च स्वानः स्वस्तये अग्ने त्वन्नो अन्दम उतत्राता शिवो भवाब्बरुवथ्याः वसुरग्निर्वसुश्रवा अच्छानक्षिद्युमत्तमघ्नूरइन्दाः तन्द्वाशोरिष्ठदीदिवाः सुम्नाय नूनमीमहे सखिभ्यः स नो बोधिश्रुधि हवमुरुख्याणो अघायताः समस्मात् इड ऐह्यदित एहि काम्या एत मयि वः कामधरणं भूयात् सोमानग्स्वरणं कृणुहि ब्रह्मणस्पते कक्षीवन्तञ्ज औषिजाः। जोरेवान्यो अमीवहाब्बसुवित्पुष्टिवर्धनाः सनाहासिकक्तुजस्तुराः मानः षड्घुंसो अररुखो धूर्तिः प्रणङ्मर्त्यस्य रक्षाणो ब्रह्मणस्पते महित्रीणामवोस्तुद्युक्षं मित्रस्यार्जम्मणाः दुराधरेखं वरुणस्य न हि ते खाममाचननाध्वस्वारणेखु ईशेरिपुरगषग्घुंसाः ते हि पुत्रासो अदितेः प्रजीवसे मर्त्याय ज्योतिर्जच्छन्त्यजस्रं कदाचनस्तरीरसिनेन्द्रसश्चसिदाशुखे उपोपेन्नुमघवन् भूय इन्नुते दानन् देवस्य पृच्यते तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। परिते दूढभोरथोऽस्माँ अश्नोतु विश्वतः येन रक्षसि दाशुखाः भूर्भुवः स्वाहा सुप्रजाः प्रजाभिः स्याग्सुवीरोऽवीरैः सुपोखाः पोखैः नर्जप्रजां मे पाहि षग्स्य पशून्मे पाह्यथर्जपितुं मे पाहि आगन्म विश्ववेदसमस्मभ्यं वसुवित्तमम् अग्ने सम्राडविद्युम्नमभिसह आयच्छस्व अयमग्निर्गृहपतिर्गार्हपत्याः प्रजाया वसुवित्तमाः अग्ने गृहपते विद्युम्नमभिसह आयच्छस्व अयमग्निः पुरीक्षोरयिमान् मुष्टिवर्धनाः अग्ने पुरीख्या विद्युम्नमभिसह आयच्छस्व गृहामा बिभीतमावेपध्वमूर्जं बिभ्रत एमसि ऊर्जं बिभ्रद्वाः सुमनाः सुमेधा गृहानैमि मनसा मोदमानाः जेखामध्येति प्रवसन्ये कुसौ मनसो बहुः गृहानुपयामहे तेनो जानन्तु जानताः उपहूता इह गाव उपहूता अजावयाः अधो अन्नस्य कीलाल उपहूतो गृहे कुनः क्षेमाय वः शान्त्यै प्रपद्ये शिवघुंषगमघुंषञ्जोः सञ्जोः प्रघासिनो हवामहे मरुतश्चरिषादसाः करम्भेण सजोखसाः जद्ग्रामे जदरण्ये यत्सभायाञ्जदिन्द्रिये जदेनश्चक्रेमाभयमिदन्तद्वयजामहे स्वाहा मोखूण इन्द्रात्र पृत्सु देवैरस्ति हिक्माते सुखमिन्नवयाः महश्चिद्यस्य मीडुखो जव्याह विक्मतो मरुतो वन्दते गीः अक्रन् कर्म कर्म कृताः सहभाचामयो भुवा देवेभ्यः कर्म कृत्वास्तं प्रेतस च भुवः अवभृत निचुम्बुण निचेरुरसि निचुम्पुणः अवदेवैर्देवकृतमेनो यासि खमवमर्त्यैर्मर्त्यकृतं पुरुरावणो देवरिखस्पाहि पूर्णाद्भिपरापत सुपूर्णा पुनरापत वसनेव विक्रीणावह इघमूर्जघुंशतक्रतो देहि मे ददामि ते निमे देहि निते दधे निहारञ्च हरासि मे निहारन्निहराणि ते स्वाहा अक्षन्नमीमदन्तहिजवप्रिया अधूखत अस्तोखदस्वभानवो विप्राणविष्ठयामतीजो जान्भिन्द्रते हरि। सुसन्दृशन्त्वाभ्ययं मघवन्वन्दिखीमहि प्रनूनं पूर्णबन्धुरस्तुतो जासिभ्वशाम् अनुजो जान्विन्द्रते हरि मनुन्वाह्वामहे नाराशघुंसेन स्तोमेन पितरेणाञ्च मन्मभिः आन एतु मनः पुनः क्रत्वे दक्षाय जीवसे ज्योक्च सूर्जन्दृशे पुनर्नः पितरो मनो ददातु दयभ्यो जनाः जीवं व्रातघुंसचेमहि वयघुंसोमभ्रते तव मनस्तनूखु बिभ्रताः प्रजावन्तः सचेमहि। एकते रुद्रभागः सहस्वस्राम्बिकया तञ्जुकस्वस्वाहैखते रुद्रभाग आकुस्ते पशुः। अवरुद्रमदीमह्यवदेवन्त्र्यम्बकम् जधानोऽवस्य संस्करद्यधानः श्रेयसस्करद्यधानोऽव्यवसाय यातो भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजम् सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातो त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुताः एतत्ते रुद्रावसन्ते न परो मुजवतोतीः अवततधन्वापि नाकावसाः कृत्तिवासा अहिगुंसन्नः शिवोतीः त्र्यायुघञ्जमदग्नेः कश्यपस्य त्र्यायुखम् चद्देवे खुत्र्यायुखन्दन्नो अस्तु त्र्यायुखम् शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु माम हिग्गुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वा यसुवीर्च्छाय। हरिः ॐ। एदमगन्मदेवयजनं पृथिव्या यत्र देवासु अजुघन्त विश्वे ऋक्सामाभ्यागुंसन्तरन्तो जजुर्भिरायस्पोखेण समिखामदेम इमा आपः शमुमे सन्तु देवीरोखधेत्राय स्वस्वधिते मैनघुं हिक्कुंसीः आपो अस्मान्मातरः शुन्धयन्तु घृतेन नो घृतप्वाः पुनन्तु विश्वगुंहिरिप्रं प्रवहन्ति देवीरुदिदाभ्यः शुचिरापूत एमि दीक्षा तपसोस्तनूरसितां त्वा शिवाग्गुंशकमां परिदधे भद्रं वर्णं मुख्यन्न महीनां पयोऽसिवर्चोदा असिवर्चो मे देहि भृत्रस्यासि कनीनकश्चक्षुर्दा असि चक्षुर्मे देहि चित्पतिर्मा पुनादुवाक्पतिर्मा पुनातु देवो मा सविता पुनात्वच्छदरेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतस्य यत्कामः पुनेदच्छकेयम् आवो देवास ईमहे वामं प्रयत्यध्वरे आवो देवास आशिखो जज्ञियासो हवामहे स्वाहा जज्ञं मनसः स्वाहोरोरन्तरिक्षात् स्वाहाद्यावा पृथिवी स्वाहा भातादारभे स्वाहा। आकूत्यै प्रयुजेऽग्नये स्वाहा मेधायै मनसेऽग्नये स्वाहा दीक्षायै तपसेऽग्नये स्वाहा सरस्वत्यै पूषणेऽग्नये स्वाहा आपो देवीर्बृहतीर्विश्वशम्भुवोऽद्या वा पृथिवी उरो अन्तरिक्ष बृहस्पतये हविखाभिधेम स्वाहा विश्वो देवस्य नेतुर्मर्तोऽब्बुरीतसख्यम् विश्वो राय एकुद्यदिद्युम्नं वृणीत पुख्यसे स्वाहा ऋक्सामयोः शिल्पेस्थस्ते वामारभेते मा पातमास्य यज्ञस्योदृचाः शर्मासि शर्म मे यच्छ नमस्ते अस्तु मामाहिगुंसीः ऊर्गस्याङ्गिरस्यूर्णं हृदा ऊर्जं मयि धेहि सोमस्य नीविरसिभृष्णोः शर्मासि शर्म जजमानस्यैन्द्रस्य जोनिरसि सुसस्याः कृखीयस्कृधि उच्छ्रयस्व वनस्पद ऊर्ध्वो मा पायजघुंहस आस्य यज्ञस्योदृचाः व्रतं कृणुत व्रतं कृणुताग्निर्ब्रह्माग्निर्जज्ञो वनस्पतिर्जज्ञियाः दैवीन्धियं मनामहे सुमृडीकामविष्टये वर्चोधाञ्जज्ञवाहसघु सुतीर्थानो असद्वशे जे देवा मनुजाता मनोयुजो दक्षक्रतवस्तेनो वन्तु तेनाः पान्तु तेभ्यः स्वाहा श्वात्राः पीता भवत जूयमापो अस्माकमन्तरुदरे सुषेवाः ता अस्मभ्यमयक्ष्मा अनमीवा अनागसाः स्वदन्तु देवीरमृता अरेता वृधाः इयन्ते जज्ञियातनूरपो मुञ्चामि न प्रजाम् अग्हुहोमुचाः स्वाहा कृताः पृथिवीमा विशत पृथिव्या सम्भव अग्नेत्वग्हुं सुजागृहिभ्यग्हुं सुमन्दिखीमहि रक्षाणु अप्रयुच्छन् प्रबुधेनः पुनस्कृधि पुनर्मनः पुनरायुर्म आगन् पुनः प्राणः पुनरात्मा म आगन् पुनश्चक्षुः पुनः श्रोत्रं म आगन् वैश्वानरो अदब्धस्तनुपा अग्निर्नः पातु दुरितादवद्यात् त्वमग्नेऽव्रतपा असि देव आमर्त्येऽखवा त्वञ्जज्ञेऽख्वीड्यः रास्वे यत्सोमा भूयो भरदेवो नः सविताभ्यसुवर्दाताभ्यस्वदात एघाते शुक्रतनूरे तद्वर्चस्तया सम्भवभ्राजं गच्छ जूरसि धृता मनसा जुष्टा विष्णवे तस्यास्ते सत्यसवसाः प्रसवे तन्वो जन्त्रमशीय स्वाहा शुक्रमसि चन्द्रमस्यमृतमसि वैश्वदेवमसि चेदसि मनासि धीरसि दक्षिणासि क्षत्रियासि जज्ञियास्यदितिरस्युभयताः शीर्ष्णी सा नः सुप्राची सुप्रतीच्येधिमित्रस्त्वापदि बध्नीतां पूघाध्वनस्पात्विन्द्राय ध्यक्षाय अनुत्वा माता मन्यतामनुपितानुभ्राता सगर्भ्योऽनुसखा सयूथ्याः सा देवी देवमच्छेहीन्द्राय सोमघ्नू रुद्रस्त्वा वर्तयतु स्वस्ति सोमसखा पुनरेहि वस्व्यस्य दितिरस्यादित्यासि रुद्रासि चन्द्रासि बृहस्पतिष्ट्वा सुम्ने रम्णातु रुद्रोऽब्बसुभिराचके आदित्यास्त्वा मूर्धन्नाजिघर्मि देवयजने पृथिव्या इडायास्पदमसि घृतवत्स्वाहा। अस्मे रमस्वास्मे ते बन्धुस्त्वे रायो मे रायो माभ्ययघ्रायस्पोखेण बीयौक्मतो रायाः समख्येरेभ्याधिया संदक्षिणयोरुचक्षसा माम आयुः प्रमुखीर्मो अहन्तवभीरं भिदेय तव देवि सन्दृशि। एकते गायत्रो भाग इति मे सोमायब्रूतादेकते त्रैष्टुभो भाग इति मे सोमायब्रूतादेकते जागतो भाग इति मे सोमायब्रूताच्छन्दो नामानाघ्नु साम्राज्यं गच्छेति मे सोमायब्रूता दास्माकोऽसि शुक्रस्ते गृह्योऽभ्यचितस्त्वाभ्यचिन्वन्तु अभित्यन्देवघ्नु सवितारमोऽन्योः कविक्रतुमर्चामि सत्यसवघ्नु रत्नधामभिप्रियं मतिं कविम् ऊर्ध्वादस्याम त्रिभा अदिद्युतत्सवीमनिहिरण्यपाणिरमिमीत सुक्रतुः कृपा स्वाहा। प्रजाभ्यस्त्वा प्रजास्त्वानुप्राणन्तु प्रजास्त्वमनुप्राणिः शुक्रं त्वा शुक्रेण क्रीणामि चन्द्रं चन्द्रेणामृतममृतेन सग्मे ते गोरस्मे ते चन्द्राणि तपसस्तनूरसि प्रजापतिर्वर्णः परमेण पशुना क्रियसे सहस्रभोगं बुघेयम् मित्रो न एहि सुमित्रध इन्द्रस्योरुमाविश दक्षिणमुषन्नुषन्दगुस्यो नहास्यो नम स्वानभ्राजाङ्घारे बम्भारे हस्तसुहस्तकृशानवेते वाः सोमक्रयणास्तान् रक्षध्वं मावोदभन्न परिमाग्ने दुश्चरिताद्बाधस्वामा सुचरिते भज उदायुखास्वायुघोदस्थाममृताम् अनु प्रतिपन्थामपद्महि स्वस्ति गामनेह सम्म जेन विश्वाः परिद्भिखोऽभ्रेणक्तिभिन्दते वसु अदित्यास्त्वगस्य दित्यै सद आसीद अस्तब्नाद्यां बृखभो अन्तरिक्षममिमीदबरिमाणं पृथिव्याः आसीदद्विश्वा भुवनानि सम्राट् विश्वेत्तानि वरुणस्य व्रतानि वने कुभ्यन्तरिक्षन्तदान वाजमर्वत्सुपय उस्रियासु हृत्सुक्रतुं वरुणो विक्ष्वग्निन् दिवि सूर्यमदधात् सोममुद्रौ सूर्यस्य चक्षुरारोहाग्ने रक्षणः कनीनकम् यत्रैतशेभिरीयसे भ्राजमानोऽभिपश्चिता उस्रावेतन्धूरेखाहौ जुज्येधामनश्रू अवीरहणौ ब्रह्मचोदनौ स्वस्ति जजमानस्य गृहान् गच्छतम् भद्रो मेऽसि प्रत्यवस्वभुवस्पते विश्वान्यभिधामानि मात्वा परिपरिणोऽभिदन्मात्वा परिपन्थिनोऽभिदन्मात्वाभ्रका अघायवोऽभिदन्न श्येनो भूत्वा परापत जजमानस्य गृहान् गच्छतन्नौ संस्कृतम् नमो मित्रस्य वरुणस्य चक्षसे महो देवाय तद्रेतघ्सपर्झत दूरे दृशे देवजाताय केतवे दिवस्पुत्राय सूर्जाय शघ्सत वरुणस्योत्तम्भनमसि वरुणस्य स्कम्भसर्जनीस्थो वरुणस्य रेतसदन्यसि वरुणस्य रेतसदनमसि वरुणस्य रेतसदनमासीद जाते धामानि हविखा जजन्ति ताते विश्वा परिभूरस्तु जज्ञम् गयस्फानः प्रतरणः सुवीरो वीरः प्रचरासु मधुर्झान्न। हरिः ॐ। अग्नेस्तनूरसि विष्णवे त्वा सोमस्य तनूरसि विष्णवे त्वा तिथेरादित्यमसि विष्णवे त्वा श्येनाय त्वा सोमभृते विष्णवे त्वाग्नये त्वा रायस्पोखदे विष्णवे त्वा अग्नेर्जनित्रमसि बृखणौ स्थ उर्वश्यस्यायुरसि पुरूरवा असि गायत्रेण त्वाच्छन्दसा मन्धामित्रेष्टुभेन त्वाच्छन्दसा मन्धामि जागतेन त्वाच्छन्दसा मन्धामि भवतन्नः समनसौ सचेतसा वरेपसौ मा यज्ञगुं हिगुं शिष्टं मा यज्ञपतिं जातवेदसौ शिवौ भवतमद्यनः। अग्नावग्निश्चरति प्रविष्ट अर्घीणां पुत्रो अभिषस्ति पावा स नः स्यो नः सुयजा जजेह देवेभ्यो हव्यगुं सदमप्रयुच्छन् स्वाहा। आपतये त्वा परिपतये गृह्णामि तनूनप्त्रे शाक्वराय शक्वन ओजिष्ठाय। अनादृष्टमस्य नादृख्यं देवानामोजो नभिषस्त्यभिषस्तिपा अनभिषस्तेऽन्यमञ्जस सत्यमुपगेकगुस्विते माधाः। अग्नेव्रतपास्त्वे व्रतपाजातव तनूरियज्ञुसा मयिजो मम तनूरेखा सा त्वयि। सहनौ व्रतपदे व्रतान्यनुमे दीक्षां दीक्षापतिर्मन्यतामनुतपस्तपस्पतिः। अग्ंशुरग्ंशुष्टे देव सोमाप्यायतामिन्द्रायैकधनविदे आतुभ्यमिन्द्रः प्यायतामात्वमिन्द्राय प्यायस्व। आप्याययास्मान् सखीन् सन्यामेधया स्वस्ति ते देव सोमसुत्यामशीय। एष्टारायाः प्रेखे भगाय ऋतमृतवादिभ्यो नमोद्याव पृथिवी अभ्याम्। जाते अग्नेयाः शयातनुर्वरेष्ठा उग्रं वचो अपावधीयत्वेघं वचो अपावधीयत् स्वाहा। जाते अग्नेरजाः शयातनुर्वरेष्ठा उग्रं वचो अपावधीयत्वेघं वचो अपावधीयत् स्वाहा। जाते अग्ने हर्षया तनुर्वरेष्ठा उग्रं वचो अपावधीयत्वेघं वचो अपावधीयत् स्वाहा। तप्ताय नीमे वित्ताय नीमे स्यवतान्मानाथितादवतान्माभ्यथितात विदेदग्निर्नभो नामाग्ने अङ्गिर आयुनानां नेहि जोऽस्यां पृथिव्या मसि जत्तेना दृष्टन्नाम जज्ञियन्तेन त्वा दधे विदेदग्निर्नभो नामाग्ने अङ्गिर आयुना नाम्ने हि जोद्वितीयस्यां पृथिव्यामसि जत्तेना दृष्टन्नाम जज्ञियन्तेन त्वा दधे विदे दग्निर्नभो नामाग्ने अङ्गिर आयुना नाम्ने हि जस्तृतीयस्यां पृथिव्यामसि जत्तेना दृष्टन्नाम जज्ञियन्तेन त्वा दधे अनुत्वा देववीतये सिग्गुञ्जसि सपत्नसाहि देवेभ्यः कल्पस्व सिग्गुञ्जसि सपत्नसाहि देवेभ्यः शुन्धस्व सिग्गुञ्जसि सपत्नसाहि देवेभ्यः शुम्भस्व। इन्द्रघोषस्त्वावसुभिः पुरस्तात्पातु प्रचेतास्त्वा रुद्रैः पश्चात्पातु मनोजवास्त्वा पितरेभिर्दक्षिणतः पातु विश्वकर्मा त्वादित्यैरुत्तरतः पात्विदमहन् तप्तं बार्बहिर्धा जज्ञान्निः सृजामि। सिग्गुञ्जसि स्वाहा सिग्गुञ्जस्यादित्यवनिः स्वाहा सिग्गुञ्जसि ब्रह्मवनिः क्षत्रवनिः स्वाहा सिग्गुञ्जसि सुप्रजावनिरायस्पोकवनिः स्वाहा सिग्गुञ्जस्यावह देवान् यजमानाय स्वाहा भूतेभ्यस्त्वा ध्रुवोऽसि पृथिवीन्द्रगुंहध्रुवक्षेदस्यन्तरिक्षन्द्रगुंहाच्युतक्षेतसि दिवन्द्रगुंहाग्नेः पुरीखमसि जुञ्जते मन उत जुञ्जते धियोऽभ्युप्राभ्युप्रस्य बृहतोऽभ्यपश्चिताः विहोत्रादधेऽब्बयुना विदेक इन्मही देवस्य सवितुः परिष्टुतिः स्वाहा। इदं विष्णुर्भिचक्रमेत्रेधा निदधे पदम् समूढमस्य वाग्गुंसुरे स्वाहा। इरावती धेनुमतीः भूतगुंसूयवसिनीमनवेदशस्या व्यस्कब्नारोदसी विष्णवे ते दाधर्थ पृथिवीमभितो मयूखैः स्वाहा। देवश्रुतौ देवेक्ष्वा गोकतं प्राचीयप्रेतमध्वरं कल्पयन्ति ऊर्ध्वं जज्ञन्नयतं जिह्वरतं स्वङ्गोष्ठमावदतं देवी दुर्जे आयुर्मा निर्बादिष्टं व्रजां निर्बादिष्टमत्र रमेधां ब्रह्मन् पृथिव्याः विष्णोर्नुकं विर्जाणि प्रवोचञ्चाः पार्थिवानिभीममे रजागुंसि जो अस्कभायदुत्तरघुंसरस्थं विचक्रमाणस्त्रेधोरुगायो विष्णवे त्वा दिवो वा विष्ण उत वा पृथिव्यामहो वा विष्ण उरोरन्तरिक्षात् उभा हि हस्ताब्वसुना प्रणस्वा प्रयच्छ दक्षिणादूतसव्याद्विष्णवे त्वा प्रदद्विष्णुस्तव देवीर्जेण मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुकुत्रिकुविक्रमणे खवदीक्षियन्ति भुवनानि विश्वा विष्णोरराटमसि विष्णोः स्नप्त्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा देवस्य त्वा सवितुः अप्रसवेश्विनोर्बाहुभ्यां पूष्णोस्ताभ्याम् आददेनार्जसीदमहगुं रक्षसाङ्ग्रीवा अपि क्रन्तामि बृहन्नसि बृहद्रवा बृहतीमिन्द्राय वाचं वद रक्षोहणं बलगहनं वैष्णवीमिदमहन्तं बलगमुत्किरामि जम्मे निष्ट्यो जममात्यो निचघा नेदमहन्तं बलगमुत्किरामि जम्मे समानुजमसमानु निचघा नेदमहन्तं बलगमुत्किरामि जम्मे सबन्धुर्जमसबन्धुर्निचघा नेदमहन्तं बलगमुत्किरामि जम्मे सजातो जमसजातो निचखानोत्कृत्याङ्किरामि स्वराडसि सपत्नः सतरराडस्य भीमातिहा जनराडसि रक्षोहा सर्वराडस्य मित्रहा रक्षोहणो वोब्बलगहनाः प्रोक्षामि वैष्णवान् रक्षोहणो वोब्बलगहनो वनयामि वैष्णवान् रक्षोहणो वब्बलगहनो वस्त्रेणामि वैष्णवान् रक्षोहणौ वां बलगहना उपदधामि वैष्णवी रक्षोहणौ वां बलगहनौ पर्जूहामि वैष्णवी वैष्णवमसि वैष्णवास्थ देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् आदधेनार्जसीदमहगुं रक्षसाङ्ग्रीवा अपि क्रन्तामि जवोऽसि जवयास्मद्वेखो जवयारातीर्दिवे त्वान्तरिक्षाय त्वा पृथिव्यै। त्वा शुन्धन्तां लोकाः पितरेखदनाः पितरेखदनमसि। उद्दीवगुस्तभानान्तरिक्षं वृणदृग्गुहस्वपृथिव्यान्द्युतानस्त्वा मारुतो मिनोतु मित्रावरुण उद्ध्रुवे न धर्मणाम्। ब्रह्मवनित्वा क्षत्रवनिरायस्पोखवनिपर्जूहामि। ब्रह्मदृग्गुंह क्षतरन्दृग्गुंहायुर्दृग्गुंह प्रजान्दृग्गुंह ध्रुवासि ध्रुवो यञ्जमानोऽस्मिन्नायतने प्रजया पशुभिर्भूयात्। घृते नद्या वा पृथिवी पूर्जेधामिन्द्रस्यच्छदिरसि विश्वजनस्यच्छाया परित्वा गर्भणो गिर इमा भवन्तु विश्वतः। वृद्धायुमनुवृद्धयो जुष्टा भवन्तु जुष्टयाः। इन्द्रस्य स्यूरसि इन्द्रस्य ध्रुवोऽसि ऐन्द्रमसि वैश्वदेवमसि विभूरसि प्रवाहणो वह्निरसि हव्यवाहनः। श्वात्रोऽसि प्रचेतास्तुथोऽसि विश्वभेदा उसि गसि कविरङ्घा रिरसि बम्भारिरवस्यूरसि दुवस्वाञ्छुन्ध्यूरसि मार्जालीयः सम्राडसि कृशानुः। परिखद्योऽसि पवमानो नभोऽसि प्रतक्वा मृष्टोऽसि हभ्यसूदन ऋतधामा सिस्वर्ज्योतिः समुद्रोऽसि विश्वभ्यचा अजोऽस्येकपादहिरसि बुध्न्यो वागस्यैन्द्रमसि सदोस्जृतस्य द्वारौ मामासन्दाप्तमध्वनामध्वपते प्रमा तिरस्वस्ति मेऽस्मिन् पथि देवयाने भूयान्मित्रस्य मा चक्षुखे क्षध्वमग्नयाः। सगराः सगरास्थ सगरेण नाम्ना रौद्रेणानीकेन पातमाग्नयाः। विपरीतमाग्नयो गोपायतमानमो वस्तु मामाहिकुंसिष्ट। ज्योतिरसि विश्वरूपं विश्वेखान् देवानाग्समित त्वग् सोमतनूकृद्भ्योद्वेखोभ्योऽन्यकृतेभ्य उरुजन्तासि वरुतग् स्वाहा। जुखाणो अप्तुराज्यस्य वेतु स्वाहा। अग्नेन यसुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् जुयोद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम। अयन्नो अग्निर्वरेवस्करेणो त्वयं मृधाः पुर एतु प्रभिन्दन्। अयं वाजाञ्जयतु वाजसातावयग्ं शत्रुवञ्जयतु जह्रेखाणाः स्वाहा। उर्विष्णो विक्रमस्वोरुक्षयाय नस्कृधि घृतं घृतयोने पिब प्रप्रयज्ञपतिन्तिरस्वाहा। देवसवितरेखते सोमस्तग्ं रक्षस्व महत्त्वादभन्न। एतत्त्वं देव सोम देवो देवां उपागा इदमहं मनुख्यान् सहरायस्पोगे न स्वाहा। निर्वरुणस्य पाशान्मुच्ये अग्नेव्रतपास्त्वेव्रतपाजा तव तनुर्मज्जभूदेखा सात्वयिजो मम तनुस्त्वज्जभूदियग्सामयि। यथा यथन्नौ व्रतपदे व्रतान्यनुमे दीक्षान् दीक्षापतिरमग्गुस्तानुतपस्तपस्पतिः। उर्विष्णो विक्रमस्वोरुक्षयाय नस्कृधि घृतं घृतयोने पिब प्रप्रयज्ञपतिन्तिरस्वाहा। अत्यन्याम् अगान्नान्याम् उपागामर्वाक्त्वा परेभ्यो विदं परोवरेभ्यः। तन्त्वा जुखामहे देव वनस्पते देवयज्ञायै देवास्त्वा देवयज्ञायै जुघन्तां विष्णवे त्वा। ओगधेत्राय स्वस्वधिते मैनग्गुं हिक्कुंसीः। द्याम्मालेखीरन्तरिक्षं मा हिक्कुंसीः पृथिव्या सम्भव। अयज्ञो हित्वा स्वधितिस्तेति जानाः प्रणिनाय महते सौभगाय। अतस्त्वं देव वनस्पते शतवलेशोऽभिरोह सहस्रवलेशाभिवयज्ञो रुहेम। हरिः ॐ। देवस्य त्वा सवितुः प्रसवेष्विणोर्बाहुभ्यां पूष्णो हस्ताभ्याम् आददेनार्जसीदमहकुं रक्षसाङ्ग्रीवा अपि क्रन्दामि। जवोऽसि जवयास्मद्वेखो जवयारातिर्दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा शुन्धन्तान् लोकाः पितरेखदनाः पितरेखदनमसि। अग्रेणीरसि स्वावेश उन्नेत्रेणामेनस्य भित्तादधित्वा स्थास्यति देवस्त्वा सविता मध्वानक्तु सुपिप्पलाभ्यस्त्वौखधियभ्यः द्यामग्रेणास्पृक्ष आन्तरिक्षं मध्येनाप्राह पृथिवीमुपरेणादृग्गुंहीः जाते धामान्युष्मसि गमध्यै गावो भूरिशृङ्गा अयासाः। अत्राह तदुरुगायस्य भृषणोः परमं पदमवभारि भूरि। ब्रह्मवनित्वा क्षत्रवनिरायस्पोकवनिबर्जुहामि। ब्रह्मदृग्गुंह क्षतरन्दृग्गुंहायुर्दृग्गुंह प्रजान्दृग्गुंह विष्णोः कर्माणि पश्यत जतु अव्रतानि पस्पशे इन्द्रस्य जुज्याः सखा। तद्विष्णोः परमं पदघुं सदा पश्यन्ति सूरयाः दिवीव चक्षुराततम्। परिवीरसि परित्वा दैवीर्भिषोऽभ्ययन्तां परिमञ्जजमानघुरायु मनुख्याणाम्। दिवाः सूनुरस्येखते पृथिव्यां लोक आरण्यस्ते पशुः। उपावीरस्युपदेवान् दैवीर्भिषः प्रागुरुषिजोबह्नितमान्न। देवत्पष्टर्वसुरमहव्याते स्वदन्ताम्। रेवतीरमध्वं बृहस्पते धारयावसूनि। रेतस्यत्वा देवहविः पाशेन प्रतिमुञ्चामि धरेखामानुखाः। देवस्य त्वा सवितुः प्रसवेष्विनोर्बाहुभ्यां पूष्णोस्ताभ्याम् अग्निघोमाभ्यान्नुष्टन्नियुनज्मि। अद्भ्यस्त्वौखधीभ्यो नुत्वा माता मन्यतामनुपितानुभ्राता सगर्भ्यो नु सखा सयूथ्याः। अग्निघोमाभ्यां त्वा जुष्टं प्रोक्षामि। अपां पेरुरस्यापो देवीः स्वदन्तु स्वात्तञ्चित्सद्देव हविः। सन्ते प्राणोऽब्बातेन गच्छताग्नुसमङ्गा निजजत्रैः सञ्जज्ञपतिराशिखा। घृतेनाक्तौ पशुंस्त्रायेथाग्नुरेवति जजमाने प्रियन्धा आविश। उरोरन्तरिक्षात् सजुवर्देवेन बातेनास्य हविकस्मना जजसमस्य तन्वा भव। बरेखो बरखीयसि जज्ञे जज्ञपतिन्धाः स्वाहा देवेभ्यो देवेभ्यः स्वाहा। माहिर्भूर्मा प्रेदा कुर्णमस्त आतानानर्वाप्रेहि। रेतस्य कुल्या उपरेतस्य पथ्या अनु देवीरापाः शुद्धाब्बोढ्वग्गुंसुपरिविष्टा देवे खुसुपरिविष्टाभ्ययं परिवेष्टारो भूयास्म। वचन्ते शुन्धामि प्राणन्ते शुन्धामि चक्षुस्ते शुन्धामि श्रोत्रन्ते शुन्धामि नाभिन्ते शुन्धामि मेढ्रन्ते शुन्धामि पायुन्ते शुन्धामि चरित्रांस्ते शुन्धामि। मनस्त आप्यायतां वाक्त आप्यायतां प्राणस्त आप्यायतां चक्षुस्त आप्यायताग्श्रोत्रन्द आप्यायताम्। जत्ते क्रूरं जदस्थितं तत्त आप्यायतान्निष्ट्यायतां तत्ते शुध्यतु समहोभ्यः। ओखधेत्राय स्वस्वधिते मैनग्गुं हिक्कुंसीः रक्षसां भागोऽसि निरस्तग्गुं रक्ष इदमहग्गुं रक्षोऽभितिष्ठामेदमहग्गुं रक्षो वबाध इदमहग्गुं रक्षोधमन्तमो नयामि। घृतेन द्यावा पृथिवी प्रोर्णुवाधां वायुवभ्यस्तोकानामग्निराज्यस्य वेदु स्वाहा। स्वाहा कृते ऊर्ध्वनभसं मारुतं गच्छतम्। इदमापः प्रवहता वद्यं च मलं च झत जच्चाभिदुद्रोहानृतं जच्च शेपे अभिरुणम्। आपो मानस्मादेन सह पवमानश्च मुञ्चतु। सन्ते मनो मनसा सम्प्राणाः प्राणेन गच्छताम्। रेदस्यग्निष्ट्वा श्रीणात्वा पस्त्वा समरिणन्वा तस्य त्वाध्राज्यै पूष्णोरगुजा ऊक्मणोऽभ्यतिकत्प्रयुतं द्वेखा। घृतं घृतपावानः पिबदभ्वसाम्भसा पावानः पिबतान्तरिक्षस्य हविरसि स्वाहा। दिशाः प्रदिश आदिशोऽभिदिश उद्दिशो दिग्भ्यः स्वाहा। ऐन्द्रः प्राणो अङ्गे अङ्गे निदीध्यदैन्द्र उदानो अङ्गे अङ्गे निधीतः। देवत्वष्टर्भूरिते सग्गुं समेतु स लक्ष्माजद्विकुरूपं भवाति। देवत्राजन्तमवसे सखायो नुत्वा माता पितरो मदन्तु। समुद्रं गच्छ स्वाहान्तरिक्षं गच्छ स्वाहा। देवघुं सवितारं गच्छ स्वाहा। मित्रावरुणौ गच्छ स्वाहा। होरात्रे गच्छ स्वाहा। छन्दाग्गुंसि गच्छ स्वाहा। द्यावा पृथिवी गच्छ स्वाहा। जज्ञं गच्छ स्वाहा। सोमं गच्छ स्वाहा। दिव्यन्नभो गच्छ स्वाहा। अग्निं वैश्वानरं गच्छ स्वाहा। मनो मे आर्द्यजच्छ दिवन्ते धूमो गच्छतु स्वर्ज्योतिः पृथिवीं भस्मना प्रेण स्वाहा। मापो मौखधीरेहिगुंसि अर्धाम्नो धाम्नो राजंस्तत्ववरुणनो मुञ्च। जदाहुरग्न्या इति वरुणेति शपामहे तत्ववरुणनो मुञ्च। सुमित्रिया न आब ओघधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् वेष्टिजञ्जभयन्द्विक्माः। हविक्मतीरिमा आपो हविक्माम् आविवासति। हविक्मान् देवो अध्वरो हविक्माम् अस्तु सूर्जः। अग्निर्वोपन्नगृहस्य सदसि सादयामीन्द्राग्न्योर्भागधेयस्थमित्रा वरुणयोर्भागधेयस्थविश्वेखान् देवानां भागधेयस्थ। अमूर्जा उपसूर्जेजाभिभासूर्जः सह तानो हिन्वन्वध्वरम्। हृदे त्वा मनसे त्वा दिवे त्वा सूर्जाय त्वा ऊर्ध्वमिममध्वरं दिवि देवे कुहोत्राजच्छ। सोमराजन् विश्वास्त्वं व्रजा उपावरोह विश्वास्त्वां व्रजा उपावरोहन्तु। शृणोत्वग्निः समिधाहवं मे शृण्वन्त्वापोऽधिकणाश्च देवीः। श्रोताग्रावाणो विदुःखो न यज्ञघ्नो शृणोतु देवाः सविताहवं मे स्वाहा। देवीरापो अपान्नपाद्यो व ऊर्मिरेह विख्य इन्द्रियावान्मदिन्तमः। तन्देवेभ्यो देवत्रा दत्तशुक्रपेभ्यो जेखां भागस्थ स्वाहा। कारिखिरसि समुद्रस्य त्वा क्षितिया उन्नयामि। समापो अद्भिरग्मत समोखधीभिरोखधीः जमग्ने पृत्सुमत्यमवाब्बाजे खुजञ्जुनाः सजन्ता शश्वतीरिखाः स्वाहा। देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् आददेरावासि गभीरमिममध्वरं कृधीन्द्राय सुखूतमम्। उत्तमेन पविनोर्जस्वन्दं मधुमन्तं पयस्वन्दं निग्राभ्यास्थदेव श्रुतस्तर्पयत मामनो मे तर्पयत वाचं मे तर्पयत प्राणं मे तर्पयत चक्षुर्मे तर्पयत श्रोत्रं मे तर्पयतात्मानं मे तर्पयत प्रजां मे तर्पयत पशून् मे तर्पयत गणान् मे तर्पयत गणा मे माभीत्रेखन्न। इन्द्रायत्वाभ्यसुमते रुद्रवत इन्द्रायत्वादित्यवत इन्द्रायत्वाभिमातिघ्ने श्येनायत्वा सोमभृतिघ्नयेत्वारायस्पोखदे जत्ते सोमदिविज्योतिर्जत्प्रतिभ्याञ्जदुरावन्तरिक्षे तेनास्मै जजमानायोरुराये कृध्यधिदात्रिभ्योचाः श्वात्रास्थभृतरतुरोराधो गूर्ता अमृतस्य पत्नीः ता देवीर्देवत्रे मञ्जज्ञन्नयतोपहूताः सोमस्य पिबत माभिर्मासं विगथा ऊर्जं दत्स्वधिखणे बीड्वीसतीयबीडयेध मूर्जं दधाधाम् पाप्माहतो न सोमः प्रागपागुदगधराक्सर्वदस्त्वादिश आधावन्तु अम्बनिःपरसमर्यर्भिदम् त्वमङ्गप्रशगुंसिखो देवाः शविष्ठमृत्यम् न त्वधन्यो मघवन्नस्ति मर्डितेन्द्रब्रवीमि ते वचः। हरिः ॐ। वाचस्पतये पवस्ववृष्णो अघ्गुंशुभ्याङ्गवस्तिपूताः देवो देवेभ्यः पवस्वजेखां भागोऽसि मधुमतीर्न इकस्कृधि जत्ते सोमादाभ्यन्नाम जागृवि तस्मै ते सोम सोमाय स्वाहा। स्वाहोर्बन्तरिक्षमन्वेमि स्वाङ्कृतोऽसि विश्वेभ्य इन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मनस्त्वाष्टु स्वाहा। त्वा सुभवसूर्जाय देवेभ्यस्त्वा मरीचिपेभ्यो देवाग्ंशोजस्मै त्वेडे तत्सत्यमुपरिप्रुता भङ्गेन हतोऽसौ फट्प्राणायत्वाभ्यानायत्वा उपयामगृहीतोऽस्यन्तर्जच्छमघवन् पाहि सोमम् उरुक्षराय एको जजस्व अन्तस्तेद्या वा पृथिवी दधाम्यन्तर्दधाम्यर्बन्तरिक्षम् सजूर्देवेभिरवरैः परैश्चान्तर्जा मे मघवन्मादयस्व स्वाङ्कृतोऽसि विश्वेभ्य इन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मनस्त्वाष्टु स्वाहा। त्वा सुभवसूर्जाय देवेभ्यस्त्वा मरीचिपेभ्य उदानायत्वा आवायो भूकशुचिपा उपनः सहस्रन्ते नियुतो विश्ववार उपोते अन्धो मध्यमयामिजस्य देवदधिके पूर्वपेयं वायवेत्वा इन्द्रवायु इमे सुता उपप्रयोभिरागतम् इन्दवो वामुषन्तिः उपयामगृहीतो जिह्वायव इन्द्रवायुभ्यान्त्वैकतेजो निः सजोखोभ्यान्त्वा अयं वां मित्रावरुणा सुताः सोम अरेता वृधा ममेदिह श्रुतगुंहवम् उपयामगृहीतोऽसि मित्रावरुणाभ्यान्त्वा। राजाभ्ययगुंससवाग्गुंसो मदेम हव्येन देवाजवसेन गावाः तान्धेनुं मित्रावरुणा जुवन्नो विश्वाः रक्तमनवस्फुरन्तीमेकतेजो निर्ऋताभ्यान्त्वा जावाङ्कषा मधुमत्यश्विना सूनृतावती तया जज्ञं मिमिक्षतम् उपयामगृहीतोऽस्यश्विभ्यन्त्वैकतेजो निर्माध्वीयभ्यन्त्वा तं रत्नधा पूर्वधा विश्वधेमथा ज्येष्ठतातिं बर्हिकदकुस्पर्विदम् प्रतीचीनं वृजनन्दो हसेधुनिमाशुञ्जयन्तमनुया सुवर्धसे उपयामगृहीतोऽसि षण्डायत्वैकतेजो निर्वीरतां पाह्यपमृष्टाः षण्डो देवास्त्वा शुक्रवाः प्रणयन्त्वनादिष्टासि सुवीरोऽवीरान् प्रजनयन् परिजभिरायस्पोखेण जजमानम् संजग्मानो दिवा पृथिव्या शुक्राः शुक्रशोचिखा निरस्ताः षण्डाः शुक्रस्याधिष्ठानमसि अच्छिन्नस्य ते देव सोम सुवीर्यस्य रायस्पोखस्य दधिताराः स्याम सा प्रथमा संस्कृतिर्विश्ववारा स प्रथमो वरुणो मित्रो अग्निः स प्रथमो बृहस्पतिश्चिकितवांस्तस्मा इन्द्राय सुतमाजुहोत स्वाहा। त्र्यम्बन्धु होत्रा मध्वोजाः स्विष्टाजाः सुप्रीताः सुहुता यत्स्वाहाय डग्नीत। अयं वेनश्चोदयत्पृश्निगर्भाज्योतिर्जरायुरजसोऽभिमाने इममपाग्गुसङ्गमे सूर्यस्य शिशुन्नविप्रामतिभिरिहन्ति उपयामगृहीतोऽसि मर्कायत्वा मनोनजे कुहवने कुतिग्मं विपः शच्याब्बनुधो द्रवन्ता आयाः सर्जाभिस्तु विण्र्यम्णो अस्याश्रीणीतादिशङ्गवस्तावेखतेजोनिः प्रजाः पायजपमृष्टो मर्को देवास्त्वामन्थिपाः प्रणयन्त्वनादृष्टासि सुप्रजाः प्रजाः प्रजनयन् परिजभिरायस्पोखेण जजमानम् संजगमानो दिवा पृथिव्या मन्थि मन्थि शोचिखा निरस्तो मर्को मन्थिनो धिष्ठानमसि जे देवासो दिव्येकादशस्थ पृथिव्या मध्येकादशस्थ अप्सुक्षितो महिनैकादशस्थ ते देवासो यज्ञमिमञ्जुखद्वम् उपयामगृहीतोऽस्याग्रयणो शिस्वाग्रयणः पाहि जज्ञं पाहि जज्ञपतिं विष्णुस्त्वामिन्द्रियेण पादविष्णुं त्वं पाह्यभिसवनानि पाहि। सोमहापवते सोमहापवते स्मै ब्रह्मणे स्मै क्षत्रायास्मै सुन्वते जजमानाय पवत इक ऊर्जे पवतेभ्य ओखदिभ्यः पवतेद्या वा पृथिवीभ्यां पवते सुभूताय पवते विश्वेभ्यस्त्वा देवेभ्य एकतेजो विश्वेभ्यस्त्वा देवेभ्यः। उपयामगृहीतोऽसीन्द्रायत्वा बृहद्वते बृहस्पत उक्थाभ्यं गृह्णामि यत्त इन्द्र बृहद्वयस्तस्मै त्वा विष्णवे त्वैकतेजो निरुक्तेभ्यस्त्वा देवेभ्यस्त्वा देवाभ्यं जज्ञस्यायुघे गृह्णामि मित्रावरुणाभ्यां त्वा देवाभ्यं जज्ञस्यायुखे गृह्णामीन्द्रायत्वा देवाभ्यं जज्ञस्यायुखे गृह्णामीन्द्राग्निभ्यां त्वा देवाभ्यं जज्ञस्यायुखे गृह्णामीन्द्रावरुणाभ्यां त्वा देवाभ्यं जज्ञस्यायुखे गृह्णामीन्द्रा बृहस्पतिभ्यां त्वा देवाभ्यं जज्ञस्यायुखे गृह्णामीन्द्रा विष्णुभ्यां त्वा देवाभ्यं जज्ञस्यायुखे गृह्णामि। मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविघ्नं सम्राजमतिथिञ्जनानामासन्नापात्रं जनयन्त देवाः। उपयामगृहीतोऽसि ध्रुवोऽसि ध्रुवक्षितध्रुवाणां ध्रुवतमोच्युतानामच्युतक्षितम एखते जोनिर्वैश्वानरायत्वा ध्रुवं ध्रुवेण मनसा वाचा सोममवनयामि। अधान इन्द्र द्विषो सपत्नाः समनसस्करत जस्ते द्रप्सस्कन्दति जस्ते अघ्गुंसृग्रावच्युतोऽधिखणयोरुपस्थात् अध्वर्जोर्वा परिवाजाः पवित्रात्तन्ते जुहोमि मनसा बखर्कृतगुस्वाहा देवानामुत्क्रमणमसि। प्राणायमेऽवर्चोदावर्चसे पवस्वभ्यानायमेऽवर्चोदावर्चसे पवस्वोदानायमेऽवर्चोदा वर्चसे पवस्ववाचे मे वर्चोदावर्चसे पवस्वक्रतुदक्षाभ्यां मे वर्चोदावर्चसे पवस्वश्रोत्राय मे वर्चोदावर्चसे पवस्वचक्षुर्भ्यां मे वर्चोदसौ वर्चसे पवेथामात्मने मे वर्चोदावर्चसे पवस्वौजसे मे वर्चोदावर्चसे पवस्वायुखे मे वर्चोदावर्चसे पवस्वविश्वाभ्यो मे प्रजाभ्यो वर्चोदसौ वर्चसे पवेधाम्। कोऽसि कतमोऽसि कस्यासि को नामासि यस्य ते नामामन्महि जन्त्वा सोमेनातितृपाम। भूर्भुवः स्वः सुप्रजाः प्रजाभिः स्याग्गुसुवीरोर्वीरैः सुपोखः पोखैः। उपयामगृहीतोऽसि मधवेत्वोपयामगृहीतोऽसि माधवायत्वोपयामगृहीतोऽसि शुक्रायत्वोपयामगृहीतोऽसि शुचयेत्वोपयामगृहीतोऽसि नभसेत्वोपयामगृहीतोऽसि नभस्यायत्वो पयामगृहीतोऽसीघेत्वोपयामगृहीतोऽस्यूर्जेत्वोपयामगृहीतोऽसि सहसेत्वोपयामगृहीतोऽसि सहस्यायत्वो पयामगृहीतोऽसि तपसेत्वोपयामगृहीतोऽसि तपस्यायत्वोपयामगृहीतोऽस्यगुंहसस्पतयेत्वा। इन्द्राग्नी आगतघुंसुतङ्गीर्भिर्नभोवरेण्यम् अस्य पातन्धिजेखिता। उपयामगृहीतोऽसीन्द्राग्निभ्यां त्वैकतेजो निरिन्द्राग्निभ्यां त्वा आघाजे अग्निमिन्धते स्त्रीणन्ति बर्हिरानुखक जेघामिन्द्रो जुवा सखा। उपयामगृहीतोऽस्यग्नीन्द्राभ्यां त्वैकतेजो निरग्नीन्द्राभ्यां त्वा ओमास्यश्चर्कणीधृतो विश्वे देवास आगत दाश्वाग्गुंसो दाशुखाः सुतम्। उपयामगृहीतोऽसि विश्वेभ्यस्त्वा देवेभ्य एकतेजो निर्विश्वेभ्यस्त्वा देवेभ्यः विश्वे देवास आगत शृणुताम इमगुंहवम् एदं बर्हिर्निखीदत। उपयामगृहीतोऽसि विश्वेभ्यस्त्वा देवेभ्य एकतेजो निर्विश्वेभ्यस्त्वा देवेभ्यः इन्द्रमरुत्व इह पाहि सोमञ्जथा शार्जाते अपि बहासुतस्य तव प्रणीति तव शूरशर्मन्ना विवासन्ति कवयः सुयज्ञाः। उपयामगृहीतोऽसीन्द्राय त्वामरुत्वत एकतेजो निरिन्द्राय त्वामरुत्वते मरुत्वन्दं भृगवं वावृधानमकवारिन्दिभ्यगुंशासमिन्द्रम् विश्वासाहमवसे नूतनायोग्रगुंसहोदामि हतगुंहुवेम। उपयामगृहीतोऽसीन्द्राय त्वामरुत्वत एकतेजो निरिन्द्राय त्वामरुत्वते। उपयामगृहीतोऽसि मरुतां त्वौजसे सजोघा इन्द्रजगणो मरुद्भिः सोमं पिबव्रतः शूरविद्वान् जहि शतरं रपमृधो नुदस्वाथा भयं कृणुहि विश्वतो नः। उपयामगृहीतोऽसीन्द्राय त्वामरुत्वत एकतेजो निरिन्द्राय त्वामरुत्वते मरुत्वां इन्द्रबृखभूरणाय पिबा सोममनुक्वधं मदाय। आसिञ्जस्व जठरे मध्व ऊर्मिन्द्रघ्नोराजासि प्रतिपत्सुतानाम् उपयाम गृहीतोऽसीन्द्राय त्वामरुत्वत एकतेजो निरिन्द्राय त्वामरुत्वते महां इन्द्रो नृवदाचरे खणिप्रा उतद्विबर्हा अमिनः सहोभिः अस्मद्र्यगवावृधेभिर्जायोरुः पृथुः सुकृतः कर्तृभिर्भूत उपयाम गृहीतोऽसि महेन्द्राय त्वैकतेजो निर्महेन्द्राय त्वा महां इन्द्रोज ओजसा पर्जन्यो वृष्टिमाम् इव स्तोमैर्वत्सस्यवावृधे उपयाम गृहीतोऽसि महेन्द्राय त्वैकतेजो निर्महेन्द्राय त्वा उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशिविश्वाय सूर्जग्स्वाहा चित्रं देवानामुदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षघुं सूर्य आत्मा जगतस्तस्थुखश्च स्वाहा। अग्नेन यसुपधाराये अस्मान् विश्वानि देव वयुनानि विद्वान् जुयोद्यस्मज्जुहुराणमेनो भूष्ठान्ते नम उक्तिं विधेम स्वाहा। अयन्नो अग्निर्वरेवस्कृणोत्वयं मृधः पुर एतु प्रभिन्दन् अयं वाजाञ्जयतु वाजसातावयघ्गुं शत्रूञ्जयतु हृखाणः स्वाहा। रूपेण वो रूपमभ्यागान्तुतो वो विश्वभेदाभिभजतु रेतस्य पथा प्रेतचन्द्रदक्षिणा विश्वाः पश्यव्यन्तरिक्षं जतस्वसदस्यैः ब्राह्मणमद्यभिधेयं पितरेमन्तं पैतृमत्यमृखिमारेखे यज्ञुसुधातु दक्षिणम् असमद्राता देवत्रा गच्छत प्रदातारमाविशत अग्नये त्वा मह्यं वरुणो ददातु सोमृतत्वमशीयायुद्धात्र एधिमयो मह्यं प्रतिग्रहीत्रे रुद्राय त्वा मह्यं वरुणो ददातु सोमृतत्वमशीय प्राणो दात्र एदिव्ययो मह्यं प्रतिग्रहीत्रे बृहस्पतये त्वा मह्यं वरुणो ददातु सोमृतत्वमशीयत्वग्दात्र एधिमयो मह्यं प्रतिग्रहीत्रे जमाय त्वा मह्यं वरुणो ददातु सोमृतत्वमशीय हयो दात्र एदिव्ययो मह्यं प्रतिग्रहीत्रे को दात् कस्मा अदात् कामो दात् कामाय दात कामो दाता कामः प्रतिग्रहीता कामै दत्ते।